यद्भद्रं तन्न आसु वा। समुपस्थितः वैदिक विद्वान् मम गुरुवर्य प्रियमातृशक्तयः तथा गुरुकुलस्य भ्रातरः भगिन्यः। अहं पूजा आर्या भवतां सर्वेषां समक्षं गुरुकुल शिक्षा प्रणाली इति विषये भाषणं प्रस्तोष्ये। गुरुणां कुलं गुरुकुलम्। एषु स्थानेषु गुरुणां समीपे स्थित्वा विद्याध्ययनं क्रियते। तस्याः पठनपाठनस्य वैदिकायाः पद्धतिः नाम गुरुकुलम् अस्ति। एषा पद्धतिः अस्मभ्यं ऋषिमुनिभिः प्रदत्ता। प्रिय श्रोतारः, महर्षि दयानंद सरस्वती सत्यार्थप्रकाशे गुरुकुलस्थापना विषये लिखितवान् यत् विद्याध्ययनस्य स्थानम् एकान्ते देशे भवेत्। पाठशालायाः सकाशात् एकयोजनम् अर्थात् चतुष्कोशमिति दूरे ग्रामः नगराणि च भवेयुः। तात्पर्यम् इदम् एव अस्ति यत् ग्रामनगरयोः कोलाहल आदि व्यवहारेभ्यः बालकाः दूरे तिष्ठेयुः। अस्मिन् विषये यजुर्वेदे कथितम् अस्ति उपध्वरे गिरिणं संगमे च नदीनां धिया विप्रो अजायत। वयं ज्ञातुं शक्नुमः यत् यस्य विद्यार्थिनः निर्माणकालः एव पर्वतानां घाटेषु नदीनां संगमे च सुरम्यस्थाने व्यतीतः अभवत्, किं सः कदापि प्रकृतिमातरं प्रति द्रोहं कर्तुं शक्नोति? गुरुकुले वसन् विद्यार्थी अनायासेनैव तस्याः स्वास्थ्याः जीवनशैल्याः अभ्यस्तः भवति। या जीवनं न केवलं रोगमुक्तं भवति अपितु दीर्घायुष्मान् अपि करोति। गुरुकुल शिक्षा पद्धतेः व्यक्तेः समग्रस्य अर्थात् सर्वांगीण विकासस्य लक्ष्ये केन्द्रिता अस्ति। यदि वयं गुरुकुल शिक्षा पद्धतेः मूल प्रकृत्याः विषये विचारयामः तर्हि द्रक्ष्यामः गुरुकुल शिक्षा प्रणाल्यां शिक्षा केवलं पुस्तकीय ज्ञानपर्यन्तं सीमिता न आसीत्। अत्र अध्ययनेन सह नैतिकता, आयुर्वेदः, शस्त्रविद्या तथा च जीवनकलाः शिक्षिताः भवन्ति।